जी अभिमन्यु जी कहिए। नमो नमो सर। हम्म। सर एक्चुअली मैं क्लास स्टार्टिंग से ही कर रहा हूँ। मतलब जब से स्टार्ट हुआ ये वाला सेशन, कल कल मेरे घर में मतलब मेरे एक चाचा जी हैं, उनका श्राद्ध संस्कार था, तो कल का मेरा क्लास छूट गया था। अच्छा कोई बात नहीं। तो कल का आज भी अभ्यास होगा। हर दिन का जो विषय है वो अगले दिन रखा जाता है कि थोड़ा सा आप जो कल पढ़े हैं उसका अभ्यास जी आपका जी हो जाए। ठीक है, चिंता मत कीजिए। आज जी। जो लक्ष्य जी है थोड़ा सा अभ्यास कल का भी करवाएंगे, थोड़ा परसों का भी और थोड़ा तरसों का भी। ठीक सर है, बाकी 2 दिन का किए हुए हैं क्लास हम। कोई बात बस नहीं। कल ही का छूट फिर गया भी है। अभ्यास होगा आपका, 2 दिन का भी होगा और कल का भी होगा। ठीक है। जी जी जी। थैंक यू सर। जी अभिमन्यु जी हाथ नीचे कर लीजिए अभी, हाँ लो कर लीजिए। ठीक है, और कोई प्रश्न है क्या? अस्तु नास्ति। अन्य आगतवन्तः वा शशाङ्कजी पश्यतु एकवारम्। अधुना तु न आगताः सन्ति। अष्टवादने एव आगच्छन्ति इति। आप म्यूट पे बोल रहे हो सर। शेखर जी, जी। महोदय ये पूछना था कि आप फिर जैसे। से 2 आईडी से जुड़े हैं, 2 आईडी को प्रवेश नहीं मिलेगा आपको, वैसे ही यहाँ स्थान नहीं मिलता है लोगों को। जी मैं कहिए शेखर जी डिस्कनेक्ट बोलिए। डिस्कनेक्ट कर देता हूँ। मैं ये बोल रहा था कि जैसे सपाद एकादशनम होता है, जैसे अर्ध स्पाद वादनम ऐसे, और ये शशांक जी पादोन। म्यूट कर रखा है क्या सबको? एक बार अनम्यूट करो तो क्या। हाँ। यः कोऽपि यदि इच्छति चेत् कर्तुं शक्नोति, चिन्ता नास्ति तत्र। अगर दृश्यते तत्र यू कांट उत एतत् यदि तत्र यदि विकल्प। कोऽपि सर् हाँ बोलिए शेखर जी बोलिए, आपका हो गया अनम्यूट। जी। हाँ। इसमें जैसे पंच वादनम और षट वादनम का बताया था, और स्पाद वादनम और अर्ध वादनम और पादोन वाद नवादनम जैसे बताया था, लेकिन उसमें अगर 6:05 हो तो कैसे बोलेंगे? हाँ, वो भी सीखेंगे आप अभी। अभी जितना बताया गया था उसमें से प्रश्न पूछ सकते हैं, उसके आगे का आज हम जानेंगे पढ़ेंगे। ठीक है। जी जी जी। मैं वो हटा रहा हूँ, मैं बंद कर देता हूँ उसको आईडी। हाँ एक ही रखिए, आप एक आईडी एक्चुअली रखिए उसमें एक। वो वीडियो नहीं आ रहा था, इसलिए मैंने उसमें कनेक्ट करना पड़ा। एक में वीडियो नहीं आ रहा था, फिर मैं यहाँ से बंद कर देता हूँ। ऐसा है ना, आप जैसे कैमरे फोन लैपटॉप कैमरा से अगर कनेक्ट कर रखी है ना, तो फिर या तो कैमरे डिस्कनेक्ट कर दीजिए फोन को। दो में से एक काम करिए, वीडियो आने लगेगा। ठीक है, मैं बंद कर देता हूँ।
नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। नमो नमः सर्वेभ्यः। तो आप लोग स्वस्थ ही होंगे, आशा करता हूं मैं हिंदी में बता देता हूं। हमारे जो अभी अभ्यास कराएंगे इस कक्षा में वो है श्री लक्ष्य जी, जो कि संस्कृत भारती के विस्तारक हैं। ये अपना घर सब कुछ त्याग करके आज कुछ वर्षों से 2 वर्ष से सिर्फ संस्कृत माता की सेवा में ही कार्यरत हैं और बहुत ही श्रद्धा भाव से संस्कृत माता की सेवा करते हैं। इनको मैं आवाहित करूंगा कि आप लोगों का जो भी मतलब पूर्वतन पाठ बिंदु है उसका अभ्यास कराएं ताकि आगे कक्षा चल सके। देखिए, अभ्यास ही बहुत आवश्यक होता है ना, अनभ्यासे विषम विद्या ऐसा कहा गया है। तो इसलिए अभ्यास कराएंगे हम लोगों का ताकि हम लोग आगे पाठ में अध्ययनरत हो सके। नमो नमः। लक्ष्य जी। सर्वेभ्यो नमो नमः। सर्वे कथं सन्ति? हम आशा कुर्मः सर्वे कुशलः स्युः। इदानीं हम सः एषः एषा सा स्पष्टं कर्तुं शक्नुमः। अद्य हम किञ्चित् अव्यपदानि अभ्यास कुर्मः। यथा अस्ति अत्र तत्र, तो इदानीं हम अव्यपदानि अभ्यास कुर्मः। अत्र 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 दन्तकूर्चः अस्ति। अत्र दन्तकूर्चः अस्ति। अत्र दन्तकूर्चः अस्ति। दन्तकूर्चः कुत्र अस्ति? दन्तकूर्चः अत्र अस्ति। दन्तकूर्चः कुत्र अस्ति? दन्तकूर्चः अत्र अस्ति। माला अत्र अस्ति। माला अत्र अस्ति। यः अपि पार्श्वे अस्ति। सर्वे अत्र अत्र माला अस्ति। मापिका अत्र अस्ति। मापिका अत्र अस्ति। समदंशिका अत्र अस्ति। समदंशिका अत्र अस्ति। सर्वे जानन्ति वा किमस्ति? ओष्ठरागः। ओष्ठरागः अत्र अस्ति। ओष्ठरागः अत्र अस्ति। अत्र किं किम् अस्ति? अत्र किं किम् अस्ति? अभिमन्यु महोदय, अत्र किं किम् अस्ति? अत्र पुस्तकम् अस्ति। अत्र पुस्तकम् अस्ति। अभिनय दृष्ट्वा एव वदनीयः। आरती महोदय, अत्र किम् अस्ति? आगच्छति वा? आरती महोदय, आवाहन महोदय, अत्र किं किम् अस्ति? वदतु आवाहन महोदय, अत्र किम् अस्ति?
ये मानिए हाँ दिख नहीं बदल रहा है, मानिए दिख नहीं रहा है इसमें, दिख नहीं रहा है आपके नहीं दिख रहा है। समीप किं किम् अस्ति एवं वदतु। अत्र पुस्तकमस्ति, अत्र लेखनी अस्ति, अत्र सङ्गणकम् अस्ति, अत्र युतकम् अस्ति, अत्र क्षम्यताम्। हरि ओम, ध्वनि आगच्छति वा? अग्रे चलतु, अग्रे बहुत अस्तु। अत्र ओष्ठरागः अस्ति, तत्र मार्गः अस्ति, तत्र मार्गः अस्ति, तत्र मार्गः अस्ति। मार्गः कुत्र अस्ति? तत्र मार्गः अस्ति। तत्र वृक्षः अस्ति, तत्र वृक्षः अस्ति। तत्र किं किम् अस्ति? नीरज महोदय, तत्र किम् अस्ति? ध्वनि न आगच्छति। नीरज महोदय, हरि ओम। शेखर महोदय, तत्र किम् अस्ति? तत्र स्कूल अस्ति। एकमेक यस्यापि नाम भवेत् तदेव अन्म्यूट् करोतु। शेखर महोदय, तत्र किम् अस्ति? तत्र स्कूल अस्ति। स्कूल, तत्र विद्यालयः अस्ति। बोलिए, तत्र विद्यालयः अस्ति। तत्र विद्यालयः अस्ति। तत्र विद्यालयः अस्ति। नीरज महोदय, तत्र किम् अस्ति? ओम, नीरज महोदय, तत्र मठः अस्ति। तत्र कार्यालयः अस्ति। तत्र तत्र कार्यालयः वृक्षः अस्ति। अस्तु, उत्तमम्। ओजस्विः महोदय, तत्र किम् अस्ति? तत्र कपाट अस्ति। द्वारम् अस्ति। द्वारं, तत्र द्वारः अस्ति। द्वारम् अस्ति, तत्र द्वारम् अस्ति। तत्र द्वारः अस्ति। द्वारम्, तत्र द्वारम् अस्ति। तत्र द्वारम् अस्ति। छत को क्या बोलेंगे? तत्र आंगन। आंगन अस्ति। तत्र आंगन अस्ति। तत्र क्रीडांगणम् अस्ति। तत्र क्रीडांगन अस्ति। सिद्धेश्वर महोदय, तत्र किम् अस्ति? तत्र देवालय अस्ति। तत्र देवालयः अस्ति। अत्र ओष्ठरागः अस्ति, तत्र मार्गः अस्ति। मार्गः अस्ति। माता अत्र अस्ति वा? अस्ति वा? न। न। माता तत्र अस्ति वा? माता अन्यत्र अस्ति। अन्यत्र अस्ति। लाल किला अत्र अस्ति वा? लाल किला अत्र अस्ति। मैं सुन नहीं पा रहा हूँ, आवाज आपकी कट रही है, मैं सुन नहीं पा रहा हूँ। हरि ओम।
हरिओम। आवाज ब्रेक हो रही है बहुत ज्यादा। इदानीं नेट् समस्या अस्ति महोदय, किञ्चित् किञ्चित् कर्तनं भवति, अहं जानामि। किमस्ति? लाल् किला। लाल् किला जानाति? ओम। आम लाल् किला। आम आम लाल् किला अत्र अस्ति। लाल् किला अत्र अस्ति वा? आम न। लाल् किला तत्र अस्ति वा? लाल् तत्र किला अन्यत्र अस्ति। अन्यत्र अस्ति। लाल् किला अन्यत्र। ताजमहल अन्यत्र। ताजमहल अन्यत्र अस्ति। ताजमहल प्रधानमंत्री अत्र अस्ति वा? न। तत्र अस्ति प्रधानमंत्री तत्र अस्ति। रक्तदुर्गं दिल्ली प्रधानमंत्री तत्र अस्ति। प्रधान अन्यत्र अस्ति। अन्यत्र किं किम् अस्ति? दीपतया अन्यत्र किम् अस्ति? शान्तरा महोदय वदतु। अन्यत्र किम् अस्ति? ताजमहल अन्यत्र अस्ति। प्रधानमंत्री अन्यत्र अस्ति। मम माता अत्र अस्ति। देवः सर्वत्र अस्ति। देवः सर्वत्र। वायु सर्वत्र सर्वत्र अस्ति। वायु सर्वत्र अस्ति। वायु सर्वत्र अस्ति। इदानीम् अन्यत्र किम् अस्ति? केवलम् अत्र पुस्तकम् अस्ति। संस्कृत पुस्तकम् अस्ति। उत्तमम्। अत्र पुस्तकम् अस्ति। दीपा महोदय हरि ओम्, ध्वनि आगच्छति वा? अन्यत्र किम् अस्ति? अत्र पुस्तकम् अस्ति, अत्र लेखनी अस्ति, तत्र अन्यत्र किम् अस्ति? अन्यत्र ताजमहल अन्यत्र अस्ति। हिमाचल प्रदेश अन्यत्र अस्ति। अन्यत्र अस्ति। शिमला नगरम् अन्यत्र अस्ति। यः वस्तूनि अत्रापि नास्ति, तत्रापि नास्ति, कुत्रचित् अस्ति तो अन्यत्र अस्ति। कुत्रचित् अस्ति, अन्यत्र अस्ति। नागालैंड अन्यत्र अस्ति। असम अन्यत्र अस्ति। लाल किला रक्तदुर्गं कथं शक्यते? लाल किला रक्तदुर्गं लाल किला हिंदी वर्ड। लाल किला अन्यत्र अस्ति। रक्तदुर्गं। प्रश्नं पृच्छन्तु अत्र। एवं सर्वे म्यूट् मध्ये स्थापयति। यस्य नामं वदति केवलमेव सः वदति, इतोपि कोऽपि न वदति। उषा महोदय अन्यत्र किम् अस्ति? अन्यत्र मुंबई नगरः अस्ति। अन्यत्र मम पुत्रः अस्ति। मम पुत्रः अन्यत्र अस्ति। कः नगरं? नगरम् अस्ति। हाँ, मुंबई नगरम् अस्ति। अन्यत्र अस्ति। मुंबई नगरम् अन्यत्र अस्ति। अव्यपदं किं भवति? जानाति? हाँ जी। अव्यपदं किं भवति? अन्यत्र, अत्र, तत्र सर्वे अव्यपद अस्ति। अव्यपद किं भवति? तत्र, अत्र, तत्र, अन्यत्र, सर्वत्र, एकत्र। अस्तु, म्यूट् करोतु। अव्यपद भवति यस्य शब्द रूपं न चलति। संस्कृत मध्ये किं भवति? रूपं चलति, शब्दस्य रूपं चलति, किन्तु अव्यपद एकमेव रूप भवति, तस्य रूपः न चलति। अत्र, अत्रैव भवति। षष्ठी विभक्ति भवेत्, प्रथम विभक्ति भवेत्, अत्र, अत्रैव भवति। अत्र पुस्तकम् अस्ति, तत्र वृक्षः अस्ति, अन्यत्र लाल किला अस्ति। ईश्वरः अत्र अस्ति वा? ईश्वरः तत्र अस्ति वा? ईश्वरः अन्यत्र अस्ति वा? ईश्वरः सर्वत्र अस्ति। ईश्वरः सर्वत्र अस्ति। वायुः
सर्वत्र सर्वत्र अस्ति सर्वत्र अस्ति। हरि महोदय तत्र किं किम् अस्ति? हरि ओम हरि महोदय। नमो नमः महोदय, हरि कृष्ण। सर्वत्र किम् अस्ति? सिंजनी महोदय सर्वत्र किम् अस्ति? लेखनी अत्र अस्ति, वृक्ष तत्र अस्ति। प्रश्न सर्वत्र किं किम् अस्ति? सर्वत्र किं किम् अस्ति? वायु सर्वत्र अस्ति। ईश्वरः सर्वत्र अस्ति। ईश्वरः सर्वत्र अस्ति। उत्तमम्। आकाशः सर्वत्र अस्ति। आकाशः सर्वत्र। जी महोदय। हरि ओम। काफी समस्या भवति वा अक्षय जी? महोदय बारम्बारं लेफ्ट् भवति न। चिन्ता नास्ति। लक्ष्मीनारायण महोदय भवान् दूरवाणी विधानं कृत्वा पुनः आगच्छतु एकवारम्, अहं पश्यामि। सम्यक्, चिन्ता नास्ति। अस्तु महोदय। भवति एव। हा। नमो नमः। पश्यन्तु एकवारं, वयं ह्यः पठितवन्तः अत्र तत्र अन्यत्र एकत्र सर्वत्र कुत्र। एकमेकम् उदाहरणं यच्छन्तु, यस्य नाम वदामि स एव वदेत्। यः ज्ञातवन्तः खलु? अजय जी बोलिए, उदाहरण दीजिए एक। अजय कुमार जी बोलिए। अत्र पुस्तकम् अस्ति। पुस्तकम नपुंसकलिंगम खलु? अजय कुमार जी बोलिए। सम्यक्, धन्यवादः महोदय। अजय कुमार जी वदतु। अत्र पुस्तकम् अस्ति। मार्गम् अत्र अस्ति। न वीडियो ऑन करोतु कृपया। अत्र पुस्तकम् दर्शयतु। अत्र पुस्तकम् हस्ते अस्ति खलु? अत्र पुस्तकम्, तत्र दूरवाणी, तत्र महोदयः, अत्र शिक्षकः। नीरज जी वदतु। नीरज महोदयः वदतु कृपया। लेखनी अस्ति। शोभनम्। अत्र लेखनी अस्ति। तत्र वृक्षः अस्ति। वृक्षः अस्ति। सम्यक्, उत्तमम्। वृक्षः अस्ति। अन्यत्र कलमः कुत्र अस्ति? अन्यत्र अन्यत्र। उत्तमम्। अन्यत्र यत्र किमपि पुरतः नास्ति खलु? सामने नास्ति, अतः अन्यत्र अस्ति। प्रधानमन्त्री अस्ति, अत्र अस्ति वा? नास्ति। तत्र अस्ति वा? कोऽपि अत्र नास्ति, कुत्र अस्ति, अतः अन्यत्र अस्ति। कुतुब मीनार अन्यत्र अस्ति। देवः कुत्र सन्ति? देवः कुत्र अस्ति? देवः वायु कुत्र अस्ति? वायु कुत्र अस्ति? आकाशः कुत्र अस्ति? वायु सर्वत्र अस्ति। उत्तमम्। छात्राः एकत्र सन्ति। छात्राः एकत्र सन्ति। छात्राः कुत्र सन्ति? छात्राः एकत्र सन्ति। छात्र एकत्र सन्ति। सम्यक्, ज्ञातवन्तः खलु? ललित जी वदतु। ललित जी उदाहरण दीजिए जल्दी से जल्दी। ललित दीक्षित जी वीडियो ऑन करके रखें, आसानी होगी समझने में।
उपनयन बहुवचन अत्र के लिए अस्ति। षष्ठी, अस्थि एक के लिए। जी ललित जी। उपनयन अत्र अस्ति। उपनयन उपनेत्रम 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 अस्ति। हाँ, उपनेत्रम अस्ति। नेत्रम उपनेत्रम। उपनेत्रम हाँ, उपनेत्रम अत्र अस्ति। शोभनम। दूरवाणी तत्र अस्ति। मुंबई नगरे अन्यत्र अस्ति। मुंबई नगरम अन्यत्र अस्ति। मुंबई नगरम अन्यत्र अस्ति। हाँ। सम्यक्। शोभनं महोदय, धन्यवादः। एकवारं पश्यामः वयं किं किं पठितवन्तः। शीघ्रम् अग्रे चलामः। पश्यन्तु अत्र दृश्यते खलु। परस्परं परिचयं वयं ज्ञातवन्तः। कथं चलामः अग्रे खलु। दृश्यते वा शशांक जी? आम् आम् दृश्यते। आं महोदय दृश्यते। षष्ठी विभक्त्याम् अहं चिन्तयामि समस्या वर्तते। षष्ठी विभक्ति कारयामि। अत्र वयं पठितवन्तः भवत्याः नाम किं मम नाम गीता, भवत्याः नाम किं मम नाम सुधा। अत्र स्त्रीलिङ्गे आसीत् खलु। पुल्लिङ्गे स्त्रीलिङ्गे, पुल्लिङ्गे भवतः, स्त्रीलिङ्गे भवत्याः। दूरस्य कृते सः गणेशः, सः विवेकानन्दः पठितवन्तः वयं पूर्वम्। एषः पार्श्वे पार्श्वे अस्ति चेत् एषः मदन मोहन मालवीयः, एषः सर्वपल्ली राधाकृष्णः। अत्र अस्ति स्त्रीलिङ्गे एषा दुर्गा, एषा लक्ष्मीबाई, एषा सरस्वती। यदि दूरे अस्ति चेत् सा दुर्गा, सा भगिनी निवेदिता। नपुंसकलिङ्गे तत् वाहनं, तत् पुष्पं, तत् फलम्, एतत् पुस्तकम्। यदि पार्श्वे अस्ति चेत्, पार्श्वे अस्ति चेत् एतत् पुस्तकम्, एतत् द्वारम्, एतत् दूरदर्शनम्, एतत् पर्णम्। सः कः? सः सः कः? वदन्तु एकवारं। के कः अस्ति? चाणक्यः न, आर्यभट्टः। सः यः शून्य दत्तवन्तः खलु। एषः दयानन्द सरस्वती, सा भगिनी निवेदिता, एषा दुर्गा, तत्फल। एतत् मिलित्वा अस्ति खलु, मिश्रितम् अस्ति। अभ्यासः कृतवन्तः वयं पूर्वं ज्ञातवन्तः वयं किं किमस्ति। क्रीडकः, लेखकः, स्पर्धकः, धावकः, गायकः, नायकः। उच्चारणं सम्यक्तया श्रुण्वन्तु। अगर सुनकर आप म्यूट करके भी अभ्यास करेंगे बोलने का तो अभ्यास अच्छा हो जाएगा। क्रीडकः, लेखकः, स्पर्धकः, धावकः, गायकः, नायकः, बालकः, युवकः, सैनिकः, द्वारपालकः, आचार्यः, प्राचार्यः, वृद्धः, शिशुः, पंडितः, मूर्खः, सज्जनः, दुर्जनः। सुधाखंडः, शिलाखंडः, आसन्दः, दीर्घासन्दः, चषकः, चमसः, स्यूतः, भोजनस्यूतः, मार्जकः, धूलिमार्जकः, कंठबंधः। कंठबंधः गले में जो पहनते हैं कोई भी, टाई जो होता है ना, टाई उसको बोलते हैं। पादकोशः, वृक्षः, मार्गः, जुराब के लिए पादकोशः, वृक्षः, मार्गः, प्रकोष्ठः, वर्ग प्रकोष्ठः, हस्तः, ग्रंथः, आलिंदः, रुग्ण प्रकोष्ठः। ये हो गया स्त्रीलिंग में। तो यहाँ पर हमको क्या है, एषः सः। एषः पार्श्वे अस्ति चेत पास के लिए, सः दूरस्य कृते। ऐसे ही स्त्रीलिंगे उत्पीठिका, दीर्घ पीठिका, मापिका, तीक्ष्णिका, कपाटिका, निधानिका, पेटिका, ज्यामितीय पेटिका, लेखनी, वर्ण लेखनी, अंकनी, वर्णांकनी, मसी लेखनी, पुनः पूर्णी, वृत्तकारी, वेणी, छात्रवाहिनी, सम्मार्जनी। आप लोग जो शब्द समझ में नहीं आएगा ना, स्क्रीनशॉट लेके या फिर उसका टाइप करके आप मैसेज कीजिए, उसके पास रिप्लाई आ जाएगा आपका, उसका मतलब क्या है। ठीक है। शशांक जी पूछिए। एतत् तत्, कृष्णफलकम, श्वेतफलकम, युतकम, उरूकम, वस्त्रम, स्वेदकम, पंजीकरण, पुस्तकम, परिचय पत्रम, मानचित्रम, सूक्ष्मदर्शकम, शालन कुंड मुखावरणम। शालन कुंडम, मुखावरणम दोनों अलग अलग है। ये मुखावरणम जो मास्क पहनते हैं उसके लिए है, और शालन कुंडम भिन्नम अस्ति, हस्त प्रक्षालन से कृते कुंडम अस्ति खलु। दीर्घपीठम, क्रीडांगनम, द्वारम, वातायनम। सह सा तत् तीनों के लिए है। तो तीनों में हमें कहां पर क्या लगाना है, जहां विसर्ग आ रहा है वहां पर स लगेगा, और जहां आकारांत है या ईकारांत है वहां पर सा लगेगा, और जहां नपुंसक लिंग है अंत में म आ रहा है वहां तत् लगेगा। सम्यक्। इदानीम् अग्रे चलामः। वयं ज्ञातवन्तः पुल्लिङ्गे सः एषः कः। प्रश्नम् आगच्छति, कः एषः सः।
सा एषा का एषा सा तत् एतत् किम किम तत् एतत् नपुंसकलिंगे खलु अग्रे पठितवन्तः एव आसन्दः चषकः दन्तकूर्चः दन्तफेनः स्यूतः सुधाखण्डः वृक्षः चमसः कण्डोलः धनस्यूतः शालिका पीठिका वर्णलेखनी मापिका अवकरिका एक श्वासेन के वक्तुं शक्नुवन्ति एकवारं वदन्तु शीघ्रमेव अत्र अन्यः पांडेजी वदतु अत्र सीपी पांडेजी अस्ति खलु भवान् वदतु एकवारम् एक श्वास में बोलना है नमो नमः हाँ नमो नमः एक श्वास में बोलना है शीघ्रं वदतु सुनाई नहीं दिया ठीक से प्रश्न ठीक से सुनाई एक श्वास में इनके नाम बोलने हैं दिख रहा है ना पीपीटी हाँ हाँ इनके नाम बोलिए एक श्वास में तथा आमंडम तथा आमंडा आसंदः तत् आसंदः नहीं लगाना है केवल नाम बोलना है अस्तु सुभजीत जी बोलेंगे देखिए सुभजीत जी बोलेंगे फटाफट बोलिए महोदय आसन्दः चषकः दन्तकूर्चः दन्तफेनः स्यूतः सुधाखण्डः वृक्षः चमसः कण्डलः धनस्यूतः नहीं दिख रहा है लास्ट वाला वर्णलेखनी मापिका और अवकरिका जूम कर रखे होंगे अधिक स्थालिका और पीठिका वर्णलेखनी मापिका अवकरिका सम्यक द्विचक्रिका कपाटिका सिक्तवर्तिका अग्निपेटिका वाटिका लेखनी अंकनी घटी कूपी दर्वी लोकियानं छत्रं प्रवारकं स्वेदिकं टिप्पणी पुस्तकं ज्ञातवन्तः खलु अत्र पठितवन्तः वयं ध्रुवाणी वा कूपी वा आम कूपी वृक्षः अस्ति फलं नास्ति चषकः अस्ति जलं नास्ति कक्षा अस्ति शिक्षकः नास्ति एतत् पठितवन्तः खलु कुत्र अन्यत्र पुस्तकं वयं समयमपि ज्ञातवन्तः अत्र अस्ति खलु एकमेकं वयं गृहस्य कृते वदामः गृहे के सन्ति तस्य नाम किं खलु मम अनुजः मम अनुजस्य नाम आनन्दः एकमेकं सर्वे वदन्तु नीरज जी वदतु षष्ठी विभक्ति समयः अपि सा वैधा सा छात्रा तस्याः नाम सुनीता सम्यक अजय कुमार जी उदाहरण ददातु एक उदाहरण दीजिए तस्याः नाम रजनी कस्या और यदि पास है तो पास के लिए क्या होगा एषा एतस्याः दूरे अस्ति चेत् तस्याः पार्श्वे अस्ति चेत् एतस्याः उत्तमम् एषा तपस्विनी एतस्याः नाम शारदा यदि पार्श्वे अस्ति एषा गायिका एतस्याः नाम किम् सुभजीत जी एतस्याः नाम किम् एतस्य नाम लता एतस्य न एतस्याः नाम लता उत्तमं शोभन जी अभिमन्यु जी एषा समाज सेविका एतस्याः नाम किम् एतस्याः नाम समाज सेविका एषा समाज सेविका एतस्याः नाम सावित्रीबाई फुले शांति जी भवती वदतु एकवारम् एषा देवी एतस्याः नाम किम् एतस्याः नाम सरस्वती माँ सरस्वती विशाल जी अस्ति वा एषा का एषा नाम मणिकर्णिका क्या पूछा मैंने पहले एषा का एषा वीरांगनी एतस्याः नाम किम मणिकर्णिका एषा का एषा वाहिनी एषा देवी एतस्याः नाम किमासीत् वाहिनी हाँ पश्यन्तु मम कक्षा मम देशः मम लेखनी मम दूरवाणी मम संगणकं मम गृहं
मम किमस्ति भोजनं, मम विद्यालयः, मम प्राचार्या। सम्यक्। पुल्लिङ्गं स्त्रीलिङ्गं ज्ञातवन्तः। अत्रैव अस्ति षष्ठी भवतः भवत्याः, यानी कि आपक और आपक इत्युक्ते पुल्लिङ्गे स्त्रीलिङ्गे। तो भवतः माता भवत्याः माता, भवतः गृहं भवत्याः गृहं, भवतः अनुजः भवत्याः अनुजः, मम भवतः भवत्याः। सम्यक्। अत्र वयं पठितवन्तः एव शिवस्य पुत्रः कः? ललित जी, शिवस्य पुत्रः कः? शिवस्य पुत्रः गणेशः। गणेशस्य पिता कः? गणेशस्य पिता शिव। अग्रजः, गणेशस्य अग्रजः कः? गणेशस्य अग्रजः कार्तिकेयः। कार्तिकेय। हाँ, सम्यक्। अग्रे चलामः। इदानीं अरुणाजी वदतु। अमन चतुर्वेदी जी, अमन चतुर्वेदी जी अस्ति वा? जी। हाँ, वदतु। दुर्योधनस्य गुरुः कः? दुर्योधनस्य गुरु द्रोणाचार्यः। दुर्योधनस्य गुरु कः? बलरामः। बलरामः। द्रोणाचार्य तो आसीदेव, परञ्च तत्र सः अपि पाठितवान् आसीत्। जी जी जी। सः गदा जानाति खलु? जी। हाँ। सुप्रिया जी, सुप्रिया जी वदतु। रामस्य गुरुः कः? त्रिवेणी जी। रामस्य गुरु। विवेकानन्दस्य गुरुः कः? विवेकानन्दस्य गुरुः रामकृष्णः। द्रोणाचार्यस्य शिष्यः कः? द्रोणाचार्यस्य शिष्यः अर्जुनः। उत्तमम्। जी, तान्या जी वदतु। हेलो। हाँ, वदतु। हेलो हेलो मास्तु, हरि ओम वदतु। अत्र दशरथस्य पुत्रः का पत्नी का? दशरथस्य पत्नी का? दशरथस्य पत्नी कौशल्या। कस्य पत्नी कौशल्या? दशरथस्य पत्नी कौशल्या। उत्तमम्। कस्य पत्नी उमा? शिवस्य पत्नी उमा। कस्याः पति शिवः? उमायाः पति शिवः। स्त्रीलिङ्गे उमायाः। तो कौशल्यायाः पति कः? कौशल्यायाः पति दशरथः। कस्याः पति अर्जुनः? सुभद्रायाः पति अर्जुनः। न, सुभद्रायाः आसीत् खलु? हाँ, सुभद्रायाः पति अर्जुनः। सम्यक्। अरुन्धत्याः पति कः? अरुन्धत्याः पति वसिष्ठः। कस्याः पति वसिष्ठः? अरुन्धत्याः पति वसिष्ठः। शोभनम्, उत्तमम्। धन्यवादः। अग्रे चलामः इदानीम्। अत्र पश्यन्तु, के न उक्तवन्तः ते ये एक बार भी, जिन्होंने एक बार भी मुखोद्घाटन नहीं किया है, कक्षा में बोला ही नहीं है, तो उनका कोई लाभ नहीं कक्षा में रहने का। अतः वही लोग हाथ उठाएं केवल, और वो लोग बोलने का प्रयास करें। नहीं अभ्यास करेंगे तो फिर कुछ नहीं होगा। जी, राम शरफ जी वदतु। गंगायाः पुत्रः कः? गंगायाः पुत्रः भीष्मः। कस्याः पुत्रः भीष्मः? गंगायाः पुत्रः भीष्मः। कस्य माता गंगा? भीष्मस्य माता गंगा। कस्य माता सुमित्रा? लक्ष्मणस्य माता सुमित्रा। कस्याः पुत्रः रामः? कौशल्यायाः पुत्र रामः। हाँ, तो वैसे ही जैसा प्रश्न वैसा उत्तर है ना। यथा प्रश्नं भवति तथैव उत्तरम् आगच्छेत्। यदि स्त्रीलिंग में प्रश्नम् अस्ति चेत् स्त्रीलिंगे एव उत्तरं भवति। स्त्रीलिंगे यदि पुल्लिंगे प्रश्नम् अस्ति चेत् पुल्लिंगे एव उत्तरम् आगच्छति। सम्यक् ज्ञातवन्तः? इदानीं चलामः अग्रे। तेजस्विनी अभवत् वा भवत्या?
आम् आम् अत्र पर्यन्तं पठितवती खलु? आम् तत् सर्वं जातं। जातमस्ति? प्रथमदिवसे यत् आसीत् तत् जातम्। तत् जातमस्ति न? अवश्यं कार्यम् एकवारं समयः अस्ति इदानीं तस्मिन् क्रिया वयं पठितवन्तः एव। गच्छति, आगच्छति, पठति, लिखति, खादति, पिबति, क्रीडति, उत्तिष्ठति, उपविशति। बालकः गच्छति, आगच्छति, पठति, लिखति, खादति, पिबति, क्रीडति। बालकः गच्छति, अहं गच्छामि, भवान् गच्छतु। सम्यक्? अत्र पर्यन्तं पठितवती खलु? 1 2 3 4 अपि जातमस्ति। काकस्य कथा अपि अभवत्, समयः अपि ज्ञातवन्तः। अग्रे पाठिष्यति वा? आम् आम् करोतु करोतु। अस्तु, तेजस्विनी भगिनी सर्वे जानन्ति एव, JNU इत्यस्य शोधविभागस्य छात्रा अस्ति, सा पाठयति अस्मान्। आदौ दशवादनम्। अहं शेर् करोमि वा एकवारं? महोदय भवान् आफ् करोतु। आम्। सर्वेभ्यो नमो नमः। नमो नमः। नमो नमः। नमो नमः। अहं पूर्वम् अस्मि। अन्म्यूट् करणीयं न। म्यूट् भवन्तु सर्वे। ततः एव म्यूट् कृत्वा एव ततः एव नमो नमः एतस्य अभ्यासः अस्माकं भवेत्। भवती आगतवती प्रसन्नः जाता सन्ति खलु? एवमस्ति। भवती अन्म्यूट् करोतु। अन्म्यूट् करोतु, अन्म्यूट्। न भवति वा? कापि समस्या वर्तते। इदानीं तु जाता आसीत्। अस्तु, कार्यमेव अहं करोतु करोतु। अरे अत्र म्यूट् कृत्वा दूरवाण्या करोतु म्यूट् अन्म्यूट्। न भवति खलु? अस्तु, अहं पाठयामि वा? अहं चालयामि? न भवति वा? चिन्ता नास्ति, भवतु। करोतु भवती, प्रयत्नं करोतु, अहं पश्यामि एकवारं। सम्यक्। इहं संख्या पाठितवान्। के जानन्ति संख्यागीतं? चानिजि वदतु भवती। संख्यागीतं जानन्ति वा? ह्यः भवती एक कारितवती खलु? चान्दमिश्र महोदय अस्ति वा? नास्ति कक्षायां वा? अस्तु, अन्ये के सन्ति? दीपाजी, हाँ दीपाजी कारयतु संख्यागीतम्। 1 2 वदन्तु सर्वे। आमामाम्, अधुना सम्यक् अभवत्, करोतु। 1 2 वदन्तु सर्वे। 3 4 आनेवारि। 5 6 कराभ्यां फट्। 7 8 संस्कृतनिष्ठ। 9 10 भाषा प्रवेश। धन्यवादः। शोभनं, बहु शोभनं, कार्यतु भवति। अस्तु, अग्रे सरामः। नमो नमः। अद्य अस्माकं द्वितीयं दिनम् अस्ति। पश्यतु, अद्य अस्ति अस्माकं द्वितीयं दिनम्। अहं करोमि एकवारं स्लैड् शेर्। तदपि अभ्यासः प्रारम्भं कुर्मः। आगच्छति? फुल् स्क्रीन् जातं वा? आगच्छति? मम ध्वनिः सम्यक्? आमामां, सर्वं सम्यक् अस्ति। प्रारम्भं कुर्मः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। यतोहि अद्य द्वितीयं दिनम् अस्माकम् अस्ति। द्वितीयं दिनम् इत्युक्ते PPT इत्यस्य द्वितीयं दिनम्। तु बालकः, छात्रः, पाचकः, कन्दुकं, स्यूतः, चषकः,
वृक्षः, चमसः, कण्डोलः, दीपः, सर्वे किं? सर्वे पुल्लिङ्गे। बालकः, छात्रः, पाचकः। अत्र कन्दुकं त्यजतु केवलम्, अत्र गलती से तत् अभवत्। कन्दुकं त्यजतु, सर्वे अन्यत्र पश्यतु। किं? बालकः, छात्रः, पाचकः किं सन्ति? सर्वे किं सन्ति? पुल्लिङ्गे सन्ति। छात्रा, बालिका, उत्पीठिका, पेटिका, अवकरिका, स्थालिका, शाटिका, छुरिका, संगीत अध्यापिका, परीक्षण नलिका, कूपी, मार्जनी, जननी, अंकनी, लेखनी। एतत् सर्वं किमासीत्? स्त्रीलिङ्गे, है न? छात्रा, बालिका। तु पुल्लिङ्गे यदि अस्ति तु तत्र किं योजयामः? सः, सः, एषः, तत् योजयामः। स्त्रीलिङ्गे अस्ति तु किं योजयामः? सा, एषा। अस्तु, अग्रे नपुंसकलिङ्गे छत्रं, चतुरङ्गं, सङ्गणकं, वस्त्रं, उद्यानं, पुष्पं, फलं, पर्णं, व्यजनं, वाहनम्। एतानि सर्वं किं? तानि सर्वाणि सन्ति वस्तूनि वा नपुंसकलिङ्गे। यत्किमपि अस्ति वस्तु नपुंसकलिङ्गे अस्ति तु किं योजयामः? तत्र तत् छत्रम्, एतत् छत्रं, तत् चतुरङ्गम्, एतत् चतुरङ्गं, तत् योजयामः। अस्तु, तो एतदस्ति लिङ्गभेदः अस्माकं मस्तिष्के भवेत्, है न? इतोपि अग्रे पठामः। किं? छात्रः वा बालकः। एकः अस्ति चेत् बालकः, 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 बालकाः। सैनिकः, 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 सैनिकाः। वृक्षः, एकं वृक्षं, द्वितीयं वृक्षं, तृतीयं वृक्षं, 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 वृक्षाः, वृक्षः, वृक्षाः। स्यूतः, स्यूताः, स्यूतः, स्यूताः। विद्यालयः, विद्यालयाः। अध्यापकः, अध्यापकाः। प्रबन्धकः, प्रबन्धकाः। छात्रः, छात्राः। मार्गः, मार्गाः। आसन्दः, आसन्दाः। दीर्घासन्दः, दीर्घासन्दाः। इदानीं तदासीत् पुल्लिङ्गे। इदानीम् एका छात्रा, छात्रा, द्वितीया छात्रा, तृतीया छात्रा। तु बहुवचने किं? छात्राः। एकवचने छात्रा, बहुवचने छात्राः। संस्कृते द्विवचनमपि भवति, लिङ्गत्रयं भवति संस्कृते। परञ्च किं भवति कि द्वितीया यदि द्विवचनं यदि आगच्छति तु तर्हि भवति कि भई द्विवचनमपि अस्ति, एकवचनं, बहुवचनं। अत्र किं भवति? सरल संस्कृतमस्ति, सरलतया वयं पठामः पूर्वं, है ना? प्रथम सोपान एव अस्ति, मतलब पहला ही सोपान है, तो हम थोड़ी सरल रीति से पढ़ें। तो इसीलिए क्या है, हम पहले एक वचन देखेंगे और उसका बहुवचन देखेंगे। यदा अस्माकं स्तरवर्धनं भविष्यति, है ना, अस्माकं कोविद पर्यन्तं वयम् अस्माकं आगमनं अस्माकं किं भविष्यति, ज्ञानं भविष्यति कि द्विवचने किं भवति, है ना? छात्रा है और बहुवचने छात्रा है, तो द्विवचने किं भविष्यति, तु अग्रे आगमिष्यति। परञ्च अत्र प्रथमं सोपानमस्ति, तु एकवचनं, बहुवचनं केवलं। तु छात्रा, छात्राः। शिक्षिका, शिक्षिकाः। माला, मालाः। कपाटिका, कपाटिकाः। शिक्षिका, शिक्षिकाः। प्राचार्या, प्राचार्याः। महिला, महिलाः। उत्पीठिका, उत्पीठिकाः। पेटिका, पेटिकाः। मापिका, मापिकाः। अत्र किं वक्तुं, युवती, युवती, युवत्यः,
युवती अत्र ईकारान्त अस्ति, पूर्वं किमासीत् आकारान्त, छात्र आकारान्त आसीत्, इदानीं किमस्ति अधुना ईकारान्त है ना। युवती युवत्यः किम् आकारान्ते चलति, अस्तु चलतु। मन्ये एषा अपि बालिका, बालिका बालिकाः, नर्तकी नर्तक्यः, एतत् किम् ईकारान्त किम् आगच्छति, नर्तकी नदी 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 उद्यानमस्ति, नदी नद्यः, नदी नद्यः, नदी नद्यः, द्रोणी द्रोण्यः, लेखनी लेखन्यः, अंकनी अंकन्यः, घटी घट्यः, मार्जनी मार्जन्यः, मसी मत्स्यः। मसी जानन्ति सर्वे, मसी किं भवति? मसी इंक इंक एतदस्ति लेखनी, एतदस्ति लेखनी, परञ्च लेखनी मध्ये अपि अस्ति है ना, मध्ये अपि पतली सी भवति, तदस्ति मसी। नहीं, तत् पुनः पूर्णी अस्ति, तद् तस्य अनन्तरम् अस्ति मसी, पुनः पूर्णी अस्ति, पुनः पूर्ण्याः अन्ते अस्ति मसी। पुनः पूर्णी तस्य अन्तः अस्ति मसी, साई साई भवति खलु, इंक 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 मसी मसी भवेत्, अस्तु किञ्चित् भिन्नमेव अस्ति। इदानीम् अहं तत्त्वमपि न जानामि कि स्याहि किं भिन्नमस्ति वा किमस्ति, इदानीम् अस्माकं नूतनकालः अस्ति। कर्तरी कर्तर्यः, कर्तरी जानन्ति सर्वे, कर्तर्यः अस्ति अस्ति मम पार्श्वे, कर्तरी कर्तर्यः। पुष्पम् इदानीं तदासीत् पुल्लिङ्गे अभवत्, स्त्रीलिङ्गे अभवत्, इदानीं नपुंसकलिङ्गे। पुष्पम् पुष्पाणि, पुस्तकं पुस्तकानि, फलं फलानि, करवस्त्रं करवस्त्राणि। इदानीं पश्यतु, किम् एषः कः, एषः बालकः, एषः न सः, पश्यतु दूरे अस्ति, दूरे तु सः कः, सः बालकः, सः बालकः। इदानीं दूरे एव सन्ति, परञ्च बालकः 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 बालकाः सन्ति, तु ते बालकाः ते बालकाः, सः छात्रः ते छात्राः, सः बालकः ते बालकाः, सः शिक्षकः ते शिक्षकाः, सः कर्मकरः ते कर्मकराः, सः वर्गनायकः ते वर्गनायकाः, वर्गस्य नायकः, सः प्रधानाध्यापकः ते प्रधानाध्यापकाः, है ना, ते छात्राः, बहुवचने। इदानीं स्त्रीलिङ्गे सा छात्रा, दूरे अस्ति एका एका छात्रा, तो सा छात्रा, परञ्च दूरे छात्रा छात्रा छात्रा, बहुवचनानि बहुवचने सन्ति, है ना, तु छात्राः, तु ताः छात्राः, सा शिक्षिका ताः शिक्षिकाः, सा निरीक्षिका ताः निरीक्षिकाः, सा छात्रा ताः छात्राः, सा तंत्रज्ञा ताः तंत्रज्ञाः, बहुवचने। सा महिला ता महिलाः, सा पाचिका ताः पाचिकाः, सा नदी, इदानीम् ईकारान्त, सा नदी ताः नद्यः, सा भगिनी ता भगिन्यः, सा जननी ताः जनन्यः, सा नर्तकी ताः नर्तक, सा अभिनेत्री ताः अभिनेत्रयः, सा नदी ताः नद्यः, सा देवी ता देव्याः। इदानीम् अस्ति नपुंसकलिङ्गे, किमस्ति एतत्? पुस्तकं। दूरे अस्ति तु तत् पुस्तकं, तत्
पुस्तकं म्यूट् कुर्वन्तु सर्वे। तानि पुस्तकानि तु दूरे, तत् सङ्गणकं तानि सङ्गणकानि, तत् कन्दुकं तानि कन्दुकानि, तत् वाहनं तानि वाहनानि, तत् उद्यानं तानि उद्यानानि, तत् फलं तानि फलानि, तत् पुष्पं तानि पुष्पाणि। एकवचनं बहुवचनं। सः ते कः, इदानीं कः अपि किं कः किं कः तु अस्ति, इदानीं अब प्रश्न भी करना है ना हमें, तो कः के सा ताः का काः तत् तानि किं कानि। इदानीं पश्यामः कथं, तु ते के ते बालकाः ते बालकाः। एकवारम् एतस्य अभ्यासं कुर्मः। यथा इतः एव, सः बालकः ते बालकाः, ते के ते बालकाः। सा छात्रा ताः काः ताः छात्राः। सा नदी ताः नद्याः, ताः काः ताः नद्याः। तत् पुस्तकं तानि पुस्तकानि, तानि कानि तानि पुस्तकानि। अस्तु, इदानीं दूरे आसीत्, इदानीं पार्श्वे ते बालकाः, एते शिक्षकाः, एते का एते शिक्षकाः, एते के एते शिक्षकाः। अत्र किञ्चित् भिन्नमस्ति, अहमपि पश्यतु, त्रुटि करोमि अहमपि। एते काः वदन्ति अहमपि, काः न अत्र। एते के तो एते शिक्षकाः, अत्र ध्यानं देयम्। ताः काः ताः छात्राः, अत्र आगमिष्यति काः न, पूर्वे पुल्लिङ्गे किम्, एते के एते शिक्षकाः, अनन्तरं ताः छात्राः ताः काः ताः छात्राः। एते एताः काः एताः शिक्षिकाः। पूर्वमेव आगच्छति, अस्तु चिन्ता नास्ति। ताः काः ताः अभिनेत्रयः, अत्र अभिनेत्री अस्ति एका, परञ्च अभिनेत्री अभिनेत्री बहुवचने किम्, अभिनेत्रयः। परञ्च प्रश्नं किं भविष्यति, ताः काः, इति न भविष्यति ताः की वा कियः न, नर्तकी अस्ति तु न, अभिनेत्री अस्ति तु की न, तत्र आगच्छति ताः काः। तो ताः अभिनेत्रयः, त्रयः अभिनेत्रयः। एताः नर्तक्यः, एताः काः एताः नर्तक्यः, एताः काः एताः नर्तक्यः। तानि पुस्तकानि, कानि पुस्तकानि तु तानि पुस्तकानि। कानि पुष्पाणि तु एतानि पुष्पाणि। सः ते एषः एते सा ताः एषा एताः तत् तानि एतत् एतानि। अस्तु अग्रे। तो कः तत्तु जातं, कः के का काः किं कानि। एकवचने कः, बहुवचने के, एकवचनं का एषा का वसा का, तु बहुवचने एषा का एताः काः। नपुंसकलिङ्गे तत् किं व एतत् किं, तु बहुवचने एतानि कानि व तानि कानि। इदानीं इतोपि बहुवचने
कथं भवान् यथा अत्र सन्ति जनाः पश्यामि एकं वारम् अत्र अस्ति अनूप महोदय आशुतोष महोदय इतोपि हरीश महोदय तो यदि एकम् अस्ति यथा शशांक महोदय अस्ति तो अहं वदिष्यामि शशांक महोदय भवान् कथम् अस्ति है ना भवान् कथम् अस्ति या भवान् कः शशांक महोदय यदि अहं पृच्छामि तो भवान् कः परञ्च अत्र बहुवचने सन्ति ना पश्यन्तु अत्र कितने लोग हैं यहाँ पे अत्र आगच्छति 83 प्लस लोग तु भवन्तः भवान् एकवचने भवन्तः बहुवचने है ना एतादृश एव अत्रापि भवति यथा अत्र अस्ति आभा महोदया तु अहं पृच्छामि भवती का या भवती का यथा किमपि भवितुं शक्नोति सा यथा शिक्षिका प्राचार्या गृहिणी तु भवती का परञ्च अत्र महिला अनेकाः महिला सन्ति बहुत सारी महिलाएं तो हम किं पृच्छामि मैं क्या पूछूंगी भवत्याः काः है ना भवत्यः काः इदानीम् अहं यदि वदामि अहं तु एकवचने अस्मि परञ्च मम सम्पूर्ण परिवार अस्ति तु किं वदिष्यामि वयं है ना या अहं गच्छामि कुत्र अहम् एकाकी गच्छामि मैं खुद ही जा रही हूँ ना एकाकी एव गच्छामि तु अहं गच्छामि परञ्च मम पार्श्वे अस्ति समूहम् अस्ति भाई मेरी पूरी कक्षा अस्ति है ना पूरी कक्षा अस्ति मम पत्राचार्य सर्वे सन्ति न तु मम कक्षा अस्ति तो किं वदिष्यामि वयं एकवचनं बहुवचनं सैनिकाः शिक्षकाः एकं वारम् अत्रापि किञ्चित् अभ्यासं कुर्मः आभा महोदय भवती वदतु एते के एते सैनिकाः समीचीनं बहु सम्यक् उत्तमम् अग्रे अजय मिश्रा महोदय एते के एते शिक्षकाः एते शिक्षकाः अस्तु हेतल महोदय एते के छात्राः एते छात्राः कृपा महोदय आम् कृपा महोदय वदतु एते के एते सुधाखण्डाः बहु सम्यक् अद्यापि मास्टर् माइंड अहं निवेदनं करोमि यत् कोऽपि अस्ति अत्र मास्टर् माइंड नाम चेंज करोतु तस्य भवान् कक्षायाम् आगच्छति अत्र कक्षा चलति फॉर्मल अस्ति खलु वा इन्फॉर्मल क्षम्यतां महोदय आगच्छतु अस्तु पंकज महोदय एते के पंकज द्विवेदी एते स्यूताः एते स्यूताः समीचीनं राम महोदय राम सरफ महोदय एते के एते वृक्षाः भवत्या उभयत्र अन्म्यूट् अस्ति खलु अतः सम्यक् समस्या भवति उभयत्र अन्म्यूट् अस्ति भवती एकवारं पश्यतु अहम् अन्म्यूट् नास्मि इदानीं पश्यतु इदानीमपि आगच्छति अस्तु अभवत् इदानीं युवती युवत्यः युवती युवत्यः तु ताः काः ताः युवत्यः ताः युवत्यः
आगच्छतु इदानीं योगिता महोदया। योगिता महोदया, ताः काः? ताः युवत्याः। ताः युवत्याः। युवत्याः। युवत्याः न युवत्यः। युवती। ताः युवत्यः। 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 युवती युवत्यः। अत्र बाली ताः युवत्यः। समीचीनम्। अत्र अस्ति बालिका वा छात्रा तु छात्राः। ताः काः? छात्राः। ताः छात्राः। ताः छात्राः। इदानीम् आगच्छतु आनन्द के.एस्. महोदय। एताः काः? ध्वनि आगच्छति वा? अस्तु अग्रिमे बबिता महोदय। बालिकाः। जी महोदय। जी महोदय। एताः काः? एताः महिलाः। एताः बालिकाः। महिलाः, बालिकाः, वयस्काः भवितुं शक्नुवन्ति। अस्तु मलय महोदय। मलय महोदय, एताः काः? अस्तु अग्रे चलामः। नर्तकी। एताः नर्तक्यः। एताः नर्तक्यः, है ना? वक्तुं शक्नुमः वयस्काः। एताः वयस्काः वा नारी, है ना? नारी नार्यः। एताः नार्यः। रीता महोदया। रीता महोदया, एतानि कानि? एतानि कानि? एतानि फलानि। एतानि फलानि। एतानि फलानि। अत्र अपि ध्यान देयं, फलानि नास्ति। फलानि फूल और फूल में भेद अस्ति। तत्र भेदः भवेत्। तु फलानि न, फलानि। फ प फ ब भ म। एतानि फलानि। अग्रे एस्. शाह महोदय। एतानि कानि? एतानि पुस्तकानि। एतानि पुस्तकानि। अस्तु महोदय अस्ति भवती। ये न वदन्ति। विशाल महोदय। विशाल महोदय, एतानि कानि? एतानि पंखानि। एतानि कानि? व्यजनानि। एतानि व्यजनानि। व्यजनं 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 व्यजनानि। अग्रे त्रिवेणी महोदया। एतानि कानि? एतानि वस्त्राणि। एतानि वाहनानि। एतानि पुष्पाणि। अस्तु अग्रे सरामः। हाँ, अस्ति, है ना? अस्ति। यथा सः अस्ति, बालकः अस्ति, है ना? इतोपि स्यूतः अस्ति और सन्ति। बालकः अस्ति, बालकाः सन्ति, है ना? सः बालकः अस्ति वा एषः बालकः अस्ति। एताः एते बालकाः सन्ति। एषः बालकः अस्ति, एते बालकाः सन्ति। वैद्यः अस्ति, एषः वैद्यः अस्ति, एते वैद्याः सन्ति। एषः शिक्षकः अस्ति, एते शिक्षकाः सन्ति।
एषः वृक्षः अस्ति, ववृक्षः अस्ति, वृक्षाः सन्ति, स्यूतः अस्ति, स्यूताः सन्ति। असमानमेव अत्रापि न। शिक्षिका अस्ति, शिक्षिकाः सन्ति, छात्रा अस्ति, छात्राः सन्ति, माला अस्ति, मालाः सन्ति, कपाटिका अस्ति, कपाटिकाः सन्ति। कः अस्ति अत्र यः वदति? पश्यतु, पुनः वदामि एकवारं। बहु सम्यक् अस्ति, भवन्तः वदन्ति, बहु सम्यक्, बहु उत्तमम् अहं वदामि, परञ्च किं म्यूट कृत्वा एव। बल्कि मैं यहाँ से बोल रही हूँ, यहाँ से निर्देश भी मेरा यही रहेगा कि सब अनम्यूट करके अपने अपने पास बोले, यथा समय बोले। तथा नास्ति कि मैं बोल रही हूँ मेरे पृष्ठे कि चलो मैं भी बोल, म्यूट करके बोले, म्यूट करके बोले, म्यूट करके, कोई बिना अनम्यूट करके नहीं, सिर्फ जब बोला जाए कि अनम्यूट करके जिसका नाम बोला जाए वो बोले, है ना। और अनम्यूट करके सब कोशिश करें बोलने की, है ना। आप क्यों भी पृच्छति महोदय? ओजस्वी महोदय बहु सम्यक् अस्ति, समीचीनम्। समयः न्यूनम् अस्ति, शीघ्रं कारयतु कृपया। अस्तु, अत्र कपाटिका, कपाटिकाः, कपाटिका अस्ति, कपाटिकाः सन्ति, लेखनी अस्ति, लेखन्यः सन्ति, कूपी अस्ति, कूप्यः सन्ति, कति। इदानीं प्रश्नम् आगमिष्यति। सन्ति तु सन्ति, भाई कति सन्ति, है ना। तु स्यूताः, कति स्यूताः, कति स्यूताः सन्ति, कति वृक्षाः सन्ति, कति सुधाखण्डाः सन्ति, कति पुस्तकानि सन्ति, कति पुस्तकानि सन्ति, कति आसन्दाः सन्ति, कति लेखन्यः सन्ति, कति किं सिक्तवर्तिकाः सन्ति, कति वाहनानि सन्ति। पश्यतु, अत्र सप्ताहे कति दिनानि भवन्ति, सप्ताहे 7 दिनानि भवन्ति, वर्षे कति मासाः भवन्ति, वर्षे, पुनः कोऽपि अत्र अनम्यूट अस्ति, वर्षे कति मासाः भवन्ति, वर्षे 12 मासाः भवन्ति, हस्ते कति अङ्गुल्यः सन्ति, एकम् हस्ते तु हस्ते 5 अङ्गुल्यः सन्ति, मुखे कति दन्ताः सन्ति, अत्र अहं चिन्तयामि संख्या भिन्नमपि वक्तुं शक्नोति। तु मुखे 32 दन्ताः सन्ति, 32 इत्युक्ते 32। स्यूते कति पुस्तकानि सन्ति, तु स्यूते 5 पुस्तकानि सन्ति, है ना। भवतः कक्षायां कति छात्राः सन्ति, मम कक्षायां 30 छात्राः सन्ति, परञ्च 30 अभवत्। कति पुराणानि सन्ति, तु अस्माकं परम्परायां कति पुराणानि सन्ति, तु 18 पुराणानि सन्ति, कति राशयः सन्ति, तु 12 राशयः सन्ति। एतदपि कारयामि वा अग्रे चलामः, एतत् अनन्तरं पठामः। इदानीम् आगच्छति, पश्यतु, सप्तमी विभक्ति भवति, सप्तमी। पश्यतु, अत्र अस्ति वृक्षं, किमस्ति, वृक्षं, वृक्षं, वृक्षः कुत्र अस्ति, तु वृक्षं हस्ते अस्ति, यथा अत्र किञ्चित् अहं दर्शयामि, यथा लेखनी अस्ति, लेखनी अस्ति, हस्तः अस्ति, हस्तः अस्ति, लेखनी हस्ते अस्ति, लेखनी हस्ते अस्ति। मम सङ्गणकम् अस्ति, एतदस्ति सङ्गणकम्, सङ्गणकम् अस्ति, उत्पीठिका अस्ति, एतस्य अधः अस्ति उत्पीठिका, तो सङ्गणकं
उत्पीठिकायाम् अस्ति। अस्तु, उत्पीठिकायाम् अभवत्। अस्तु, अत्र पीपीटी मार्गे चलामः। वृक्षं हस्ते अस्ति। पश्यतु, वृक्षमस्ति, हस्तमस्ति। वृक्षं हस्ते अस्ति, हस्ते अस्ति। सुधाखण्डः अस्ति, हस्तः अस्ति। सुधाखण्डः हस्ते अस्ति। जलमस्ति, चषकः अस्ति। जलमस्ति, चषकः अस्ति। जलं चषके अस्ति। जलं चषके अस्ति। पुस्तकम् अस्ति वा पुस्तकानि वयं पठितवन्तः, तु पुस्तकानि सन्ति। उत्पीठिका अस्ति। पुस्तकानि सन्ति, उत्पीठिका अस्ति। तो पुस्तकानि उत्पीठिकायां सन्ति। अत्र अस्ति विद्यालयः। विद्यालयः अस्ति। विद्यालये किं किं भवति? विद्यालये किं किं भवति? तु विद्यालये शिक्षिका भवति। विद्यालये छात्राः सन्ति। विद्यालये व्यजनम् अस्ति। विद्यालये आसन्दम् अस्ति। विद्यालये आसन्दः अस्ति। विद्यालये उत्पीठिका अस्ति। विद्यालये मार्जनी अस्ति। विद्यालये फलकम् अस्ति। अस्तु, प्रकोष्ठः प्रकोष्ठे। विद्यालयः विद्यालये। समुद्रः समुद्रे। स्यूतः स्यूते। आसन्दः आसन्दे। घटः घटे। कार्यालयः कार्यालये। ग्रन्थः ग्रन्थे। कण्डोलः कण्डोले। देशः देशे। कटः कटे। चिकित्सालयः चिकित्सालये। तत्सर्वमस्ति सप्तमी, आधारे सप्तमी। अत्र इदानीमस्ति उद्यानम्। उद्याने किं किं भवति? अत्र किञ्चित् कुर्मः, किञ्चिदेव। आशुतोष सिन्हा महोदय, भवान् वदतु, उद्यालये क्षम्यताम्, उद्याने किं किं भवति? उद्यानमस्ति, उद्याने किं किं भवति? ओजस्वी ओजस्वी महोदय, भवान् वदतु। बालकाः अस्ति, बालकः अस्ति, बालिकाः अस्ति। बालिका अस्ति, बालकः अस्ति, वृक्षः अस्ति। पश्यतु न, चित्रमस्ति अत्र पृष्ठे। चित्रं पश्यतु। तत्र भवान् एव उक्तवान् ओजस्वी महोदय। खगः अस्ति, खगः अस्ति, फूलः अस्ति, किमस्ति? पुष्पः अस्ति, उत्पीठिका पुष्पाणि, वृक्ष। एकमेकं यस्य अहं नाम उक्तवती, किं नाम आसीत् तस्य? ओजस्वी। अस्तु, इदानीं वदाली महोदय, भवती वदतु। उद्याने उद्याने किं किम् अस्ति? उद्याने वृक्षम् अस्ति, उद्याने आसन्दः अस्ति, उद्याने बालकः अस्ति। अस्तु, अलम्। गंगा महोदय, उद्याने किं किम् अस्ति? जोशी महोदय, उद्याने किं किम् अस्ति? दीपस्तम्भः अस्ति। दीपस्तम्भः अस्ति। अस्तु, अग्रे चलामः। अत्र पश्यतु, वृक्षः अस्ति, आसन्दः अस्ति, तालाबः अस्ति, तटाकः अस्ति, वक्तुं शक्नुमः। दण्डदीपः अस्ति, दीपः भवेत्। दण्डः अस्ति, कण्डोलः अस्ति, कण्डोलः अस्ति। किं घास् किं भवति? इदानीं चिन्तयामि। तृणम् अस्ति। आमां, तृणम् अस्ति, तृणानि सन्ति। पुष्पम् अस्ति। तु कपाटिका कपाटिकायां, कक्षा कक्षायाम्। अत्रापि लिपिदोषः अस्ति। कक्ष्या नास्ति, कक्षा अस्ति। अस्तु, तु कक्षायां, वाटिका वाटिकायां,
सभा सभायां, वेदिका वेदिकायां, पाकशाला पाकशालायां, पत्रिका पत्रिकायां, माला मालायां, पेटिका पेटिकायां, सञ्चिका सञ्चिकायां, माला मालायां पुनः गच्छति, उत्पीठिका व उत्पीठिका उत न उत्पीठिका उत्पीठिकायां, दिनदर्शिका दिनदर्शिकायां, शाखा शाखायां, वार्ता वार्तायां, परीक्षा परीक्षायां। किञ्चित् अभ्यासं कुर्मः। पश्यतु, अत्र अस्ति प्रकोष्ठः, यत्र अहं यत्र अस्मि तत्र अस्ति यत्र अस्माकं छात्रावासः, तु अहमस्मि प्रकोष्ठे। अत्र इदानीं किञ्चित् तत् करोतु, आम् एक निमिष। ध्वनिः न आगच्छति भवत्याः, म्यूट् अस्ति वा? आम् वदामि। शान्ता महोदय आसीत् तत्र। शान्ता महोदय एकवारं भवती वदतु, तदा अग्रे सरामः। प्रकोष्ठे किं किम् अस्ति? प्रकोष्ठे किं किम् अस्ति? प्रकोष्ठे कपाटिका अस्ति, कपाटिकायां वस्त्राणि सन्ति। अस्तु, इदानीम् अग्रे पश्यतु। लेखनी लेखन्यां, द्रोणी द्रोण्यां, कूपी कूप्याम्, अंगुली अंगुल्यां, सप्तमी एव चलति अत्र, है ना। घटी ईकारान्त यद् भवति, पूर्वं किम् आसीत्? उत्पीठिका उत्पीठिकायां, है ना। तो किम् आसीत्? आ, उत्पीठिका में आ था, तो तस्य कृते आसीत् उत्पीठिकायां। परञ्च अत्र अस्ति लेखनी, तो लेखन्यां, द्रोण्यां, द्रोण्यां किं भवति? जलं भवति। कुप्यां किं भवति? जलम् एव भवति, है ना। अंगुली अंगुल्यां किं भवति? घट्यां वीथ्यां, प्रदर्शनी प्रदर्शन्यां, प्रदर्शनी प्रदर्शिन्यां, काशी काश्यां, देहली देहल्यां, दूरवाणी दूरवाण्यां, पुनः पूरणी, एतदस्ति पुनः पूरणी, है ना। लिफिल अहं चिन्तयामि, तु पुनः पूरणी पुनः पूरण्यां, सूची सूच्यां, है ना। विद्यालयः अस्ति, विद्यालये छात्राः पठन्ति। शिक्षकः कक्षा अस्ति, शिक्षकः कक्षायाम् अस्ति। पुस्तकालयः, पुस्तकानि सन्ति, पुस्तकालये पुस्तकानि सन्ति। अस्तु, यत् समीचीनमस्ति अहं तत् वदामि, जो सही है अहं तत् वदामि। सायं छात्राः क्रीडाङ्गणे क्रीडन्ति। अत्र किञ्चित् अभ्यासः अपि भविष्यति। अत्र पश्यतु किं किं। मम तस्यां, मम तस्याम् उपरि विश्वासः नास्ति। छात्रः संस्कृत संभाषणे कुशलः। जननी जननी मयि स्निह्यति। कस्मिन् ग्रन्थे रामकथा अस्ति? किमस्ति तु अत्र? कस्मिन् ग्रन्थे रामकथा अस्ति? एतदस्ति तु अत्र
एतस्मिन् पुस्तके उत्तमाः कथाः सन्ति। इदानीम् आगच्छति कदा। किं जातं पूर्वं? किमासीत् तत्? के, काः, कानि, है न? तत् जातम्। इदानीं कदा, कदा समय। तु प्रातः काले कदा जागरणं भवति? पश्यतु, अत्र जागरणं भवति, तस्य यः कोऽपि युवकः अस्ति तस्य जागरणं भवति। इदानीं तु षट्वादनं जागरणं भवति। कदा? अस्तु, कदा? तो कदा जागरणं भवति? षड्वादने जागरणं भवति। कदा दन्तधावनं करोति? तु सार्धषड्वादने दन्तधावनं करोमि। कदा योगाभ्यासः करोति? तु सप्तवादने योगाभ्यासं करोमि। योगाभ्यासं करोमि। कदा स्नानं करोति? भवान् कदा स्नानं करोति? तु अष्टवादने स्नानं करोमि। अच्छा, कदा भोजनं वा अल्पाहारं करोति? प्रातराशः करोति। कदा अल्पाहारं करोति? तु सार्ध अष्टवादने अल्पाहारं करोमि। कदा? कदा? कदा गच्छति? कदा विद्यालयं प्रति गच्छति? है ना? तु 9 गच्छामि। कदा किं चायं पिबति? तु 5 चायं पिबामि। कदा क्रीडति? तु 6 क्रीडामि। अस्तु, कदा किं टीवी पश्यति एषः तु? दूरदर्शनम्। दूरदर्शनम्, आम्। कदा दूरदर्शनं पश्यति? तु सार्ध-7 अहं चिन्तयामि, सार्ध-6 तु सार्ध-6 दूरदर्शनं पश्यामि। कदा भोजनं करोति? कदा भोजनं करोति? तु 8 भोजनं करोमि। कदा इदानीं पठति एषः? तु कदा पठति? तु 9 पठामि। कदा स्वपीति वा कदा शयनं गच्छति? शयनं प्रति गच्छति? तु 10 शयनं करोमि। कदा? तु सूर्योदयः कदा भवति? सूर्योदयः प्रभाते भवति। भवान् कदा विद्यालयं गच्छति? अहं 10 विद्यालयं गच्छामि। अवकाशः कदा भवति? अवकाशः रविवासरे भवति। संगीतकक्षा कदा भवति? संगीतकक्षा 3 भवति। कदा गृहम् आगच्छति? कदा गृहम् आगच्छति? तु 2 गृहम् आगच्छामि। भवान् कदा क्रीडति? है ना, क्रीडा आवश्यकमस्ति। तु भवान् कदा क्रीडति? अहं सायं क्रीडामि। भोजनावकाशः कदा भवति? तु भोजनावकाशः 1 भवति। भवान् कदा शयनं करोति? कदा शयनं करोति? तु अहं 10 शयनं करोमि। कदा? अस्तु, इदानीं किञ्चित् वासराणां नामानि वयं पश्यामः। यतोहि किमस्ति कि कल जब हम मिलेंगे तो किं भवेत् कि अस्माकं पार्श्वे अस्माकं दिनचर्या भवेत्। अद्य वयं कृतवन्तः कदा किं करोति वयं, है न, स्नानं कदा करोमि, तत् किं करोमि, अन्यत् किं करोमि, अनन्तरं किं करोमि। तु अग्रे किं करोतु, एकं वारं स्वयं दिनचर्या लिखतु, स्वस्य दिनचर्या लिखतु। तो तस्य कृते वासरमपि आवश्यकं कि रविवासरे अहम् एतत् करोमि, गुरुवासरे एतत् करोमि। तु वासरं पश्यामः। रविवासरः, सोमवासरः, मंगलवासरः, रविवासरः, सोमवासरः, मंगलवासरः, बुधवासरः, गुरुवासरः, शुक्रवासरः, शनिवासरः, पूर्वम् अनन्तरं
रविवासर अनन्तरं न पूर्वम् एतदेव पश्यामः। रविवासरः, सोमवासरः, गुरुः, शनिवासरः। कोऽपि किमपि वदति वा? अस्तु, एकम् इतोपि कुर्मः। अस्ति अस्माकं पार्श्वे समयः, अहं चिन्तयामि किञ्चित् कुर्मः। अत्र आगच्छामि। इदानीम् अत्र पश्यतु। आगच्छति वा? अस्तु, पश्यतु अत्र, इदानीं पश्यतु। अद्यः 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 अहं किं करोमि? अद्यः अहम् अत्र पठामि, अद्यः अहम् इतोपि लिखामि, न? श्वः, परश्वः, प्रपरश्वः। यथा अद्य किमस्ति? अद्य किं वासरः अस्ति? अद्य रविवासरः अस्ति। श्वः श्वः सोमवासरः, अद्य रविवासरः, श्वः सोमवासरः। परश्वः परश्वः किं वासरः? परश्वः किं वासरः? कोऽपि एकं वदतु। नामे मंगलवारस्यः। मंगलवासरः। अद्य, श्वः, परश्वः, प्रापरश्वः। प्रापरश्वः किं वासरः? बुधवासरः। बुधवासरः। प्रापरश्वः बुधवासरः। अद्य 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 ह्यः ह्यः ह्यः। इदानीम् अहं यदा कदापि आगमिष्यामि अहं तु ह्यः किम् आसीत्? अद्य रविवासरः, तु ह्यः शनिवासरः। ह्यः शनिवासरः आसीत्। षष्ठी विभक्ति कृतवन्तः। रामस्य पिता दशरथः। कदा कृतवन्तः? कदा? कदापि आगतम् अद्य तु कदा कृतवन्तः? ह्यः ह्यः। अद्य ह्यः ह्यः। अद्य अस्ति किमस्ति? रविवासरः। अद्य रविवासरः। ह्यः शनिवासरः। परह्यः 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 किं वासरः? परह्यः शुक्रवासरः। प्रापरह्यः किं वासरः? प्रापरह्यः बुधवासरः। शुक्रवासर गुरुवासरः। समय जाता अस्ति। आम् आम्, गुरुवासरः। अस्तु, अद्य, श्वः, परश्वः, प्रापरश्वः, ह्यः, परह्यः, प्रापरह्यः अभवत्। अस्तु, शान्ति मंत्र करणार्थे अहम् आह्वयामि तमन्ना भगिन्याः। सा शान्ति मंत्रं कारयति। अस्माकं विस्तारकः यः अस्ति लक्ष्मीमहोदयः, स शान्ति मंत्रं कारयति। शान्ति मंत्रः। सर्वे हस्ते योजित्वा उपविशतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु कामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।
ओम शांति शांति शांति। नमो नमः। शुभरात्रि। प्रश्नम् अस्ति चेत् पृच्छन्तु। किमस्ति, अस्माकं विश्वे ब्रह्माण्डे बहवः जनाः सन्ति, अरबो खर्बो बिलियन् ट्रिलियन्स् जनाः सन्ति खलु। परञ्च वयमेव संस्कृतम् अत्र पठामः। सम्पूर्ण विश्वे वयं भारते उत्पन्नाः जाताः सन्ति, तथापि भारते अपि जनाः कोटि जनाः सन्ति खलु, शतकोटिजनाः सन्ति, तथापि वयमेव संस्कृतं पठामः। अतः वयं समयेन आगच्छामः। इदानीमपि न ज्ञातवन्तः वयं, समयः न्यूनः अस्ति। समयेन न आगच्छामः चेत् न अवगच्छामः किमपि। इदानीमपि यदि समयेन न भवामः, समयेन वयं किञ्चित् अभ्यासं न कुर्मः, स्वाध्यायं न कुर्मः चेत् किमपि न अवगच्छति अतः। सम्यक्। अतः एकमेकं प्रश्नं पृच्छन्तु। योगिता जी कहिए। योगिता जी बोलिए। महोदय, हाँ, जैसे सप्तवादनः, सार्धवादनः और जैसे 8:45 होता है तो उसको कैसे बोलेंगे सर? मतलब पादोन, वही कक्षा में बताया गया था, कल भी बताया गया था। जी जी। पादोन नववादनम, 8:45 पादोन नववादनम, 8:30 सार्ध अष्टवादनम, 8:15 हो गया तो सपाद अष्टवादनम। आप पुस्तक देखेंगे तो पुस्तक में भी दिया हुआ है, पुस्तक में आप दूसरे तीसरे पाठ में दिया हुआ है समय का। थोड़ा सा पुस्तक भी आप देखें, अभ्यास करें तो ठीक रहेगा। और जो भी कक्षा में पढ़ते हैं उसका अभ्यास करते रहे आप, थोड़ा लिखना भी करें, लेखन भी करें साथ में, यदि संभव हो। जब भी कहा जाता है बोलने के लिए तो सभी बोलें, पर म्यूट करके, क्योंकि उच्चारण होगा तभी आपको समझ में आएगा कुछ कि क्या बोला मैंने, क्या समझा, इसका उच्चारण क्या है, इसको कैसे पढ़ेंगे। ठीक है, धन्यवाद। हुआ है कि अभी तक हम लोग ने 2 दिन का ही पाठ्यक्रम किया है और 4 दिन हो चुके, है ना। अतः हम बार बार केवल प्रश्नों को लेते रहेंगे तो कक्षा से पहले 10 मिनट आइए प्रश्न है तो, और अन्यथा बात तक रहिए। बीच में प्रश्न मत कीजिएगा, और म्यूट अनम्यूट तो बिल्कुल मत कीजिएगा जब तक नाम ना कहा जाए, क्योंकि विषय बहुत सारे अवशिष्ट हैं अभी। हाँ अजय जी पूछिए, अजय जी बोलिए। महोदय जी, मैं कह रहा था कि जब कोई नया टॉपिक आता है तो अगर आधा मिनट भी उसका थोड़ा सा बता दे। जैसे आज सप्तमी विभक्ति एकदम से शुरू हुई तो मैं कनेक्ट नहीं कर पाया कि पीछे मतलब किस चीज के लिए ये एकदम से हुआ, तो वो थोड़ा सा अगर एक टॉपिक आप उसको कनेक्ट अपने आप कर लेगा वो, जब आप उसको समझेंगे। केवल उसको आप संशय के रूप में मत देखिए, आप उसको देखिए चल क्या रहा है। उसके बाद आपका अभ्यास भी होगा, उदाहरण भी दिखाया जाएगा, 2-3 चीज साथ में होती है। उसके बाद फिर अंत में भी अभ्यास होता है, अगले दिन कक्षा होती है उसमें भी फिर अभ्यास लेते हैं जो पिछले दिन पढ़ाया है। गुरुवर, मैं अभ्यास के लिए नहीं कह रहा हूँ, मैं कह रहा हूँ कि जैसे सप्तमी भक्ति एकदम से आई तो मुझे ये नहीं पता चला कि क्यों प्रयोग हुई, किस चीज के लिए प्रयोग होती है, तो वो अगर थोड़ा सा वो आप बाद में जानेंगे। मैंने पहले भी कहा है कि व्याकरण की दृष्टि से जो हम सीखेंगे वो पाठ्यक्रम में है और वो आगे पढ़ाया जाएगा। ये केवल भाषा मुख पर आ जाए उसके लिए है। आप केवल किस चीज को क्या बोलना है इतना समझिए, उसका आधार सप्तमी होता है या संबंध षष्ठी में होता है, वो सब हम आगे कक्षा में जानेंगे ही पाठ्यक्रम में। ठीक है, यहाँ केवल आप बोलने के लिए कि मुख पर भाषा आ जाए, किस चीज को क्या बोलते हैं, केवल ये समझना है यहाँ पर कार्य। लगभग यही चीज हम दोबारा पढ़ेंगे व्याकरण की दृष्टि से जब पाठ्यक्रम पढ़ेंगे हम। ठीक है महोदय जी। एक जब छोटा सा, जैसे पहले दिन जब उद्बोधन हुआ था महोदय का, तो उन्होंने बताया था एक शिशु जब सीखता है तो वो यह नहीं जानता कि ये स्त्रीलिंग है पुल्लिंग है, पर वो सीख जाता है कि ये पेंसिल है तो ये गिरेगी, गिरेगा नहीं ना। तो इसीलिए जो शिशु है उसको व्याकरण की दृष्टि से कोई मतलब नहीं है, वो नहीं जानता, वो पढ़ा भी लिखना भी नहीं जानता, पर वो बोलना सीख जाता है भाषा को। तो अभी हम 10 दिन की कक्षा में केवल बोलना सीख रहे हैं। ठीक है महोदय जी। सिद्धेश्वर जी हरिओम। सप्तमी में प्रश्नवाचक का व्यवहार एक बार बता दीजिए।
सप्तमी में प्रश्नवाचक कुत्र होता है, कुत्र। भवान कुत्र गच्छति, भवान कुत्र अस्ति, अहम गृहे अस्मि। भवान कुत्र पठति, अहम विद्यालये पठामि। भवान कुत्र कार्यं करोति, अहम कार्यालये कार्यं करोमि। भवान कुत्र निवसति, अहम देहली, देहली भवति खलु, देहल्यां निवसामि। देहल्यां, है ना जी, सम्यक्। धन्यवाद धन्यवाद। अमन जी। जी, मुझे ये पूछना था कि भगवान के साथ मध्यम पुरुष प्रथम वचन लगेगा ना, जैसे कथम असी बोलेंगे? नहीं, भगवान के साथ नहीं लगेगा। भगवान सम्मानजनक हो जाता है तो वो मध्यम पुरुष का ही, पर हम उसमें वहां पर ती का ही प्रथम पुरुष का ही प्रयोग करते हैं। त्वम के लिए हो जाता है वो, त्वम गच्छसि, है ना। त्वम के लिए हम जब जानेंगे तब पढ़ेंगे, तब जानेंगे उसको। त्वम के लिए, मध्यम पुरुष के लिए भिन्न है। अगर आप कैसे हैं करना है तो हम भगवान कथम अस्ति, अस्ति ही होगा। हाँ, और त्वम कथम असि बोल सकते हैं, है ना। जी, धन्यवाद। आनंद जी बोलिए। सर, ये प्रेजेंटेशन शेयर करिए रिवीजन करने के लिए। हाँ जी, ये प्रेजेंटेशन शेयर करिए ना रिवाइज करने के लिए। अरे प्रेजेंटेशन वो कुछ देर के लिए होती है, यदि आपको आवश्यक है तो उसका स्क्रीनशॉट आप ले सकते हैं। वो प्रेजेंटेशन शेयर नहीं की जा सकती है, उसका आप स्क्रीनशॉट ले सकते हैं। उसके एक एक उदाहरण आपकी पुस्तक में दिए हुए हैं, यदि ठीक से देखेंगे तो। एक भी ऐसा नहीं है जो आपकी पुस्तक में नहीं हो। हर एक शब्द का प्रयोग वहां पुस्तक में किया हुआ है, वहीं से इसको बनाया गया है। हर एक पाठ से लेके इसको बनाया गया है, पूरे 10 पाठ में से। आप पुस्तक में देखेंगे यदि ध्यान से तो वहां मिलेगा आपको, हर एक चीज का अर्थ मिलेगा। शब्दार्थ भी दिया हुआ है, वेदों के नाम से लेके पुराणों के सुभाषित इत्यादि मंगलाचरण सब दिया हुआ है पुस्तक में। ठीक है जी। हरे कृष्ण जी बोलिए। नमो नमो महोदय। महोदय, स्व अध्याय करते हैं तो उच्चारण दोष को कैसे ठीक करें? हाँ, उच्चारण दोष ठीक हो जाएगा। अभी भाषा आप जानिए। जैसे महोदय, अभी मैंने उदाहरण दिया, जब उस दिन महोदय ने भी बताया, जब एक बालक बोलता है तो वो क्या बोलता है कि पापा को पापा पापा बोलता है, मम्मी को मम मम बोलता है, ताता ताता बोलता है, तो लोग हंसते हैं। ये नहीं बोलते कि ऐसे नहीं ऐसे बोल, है ना। उसको ठीक नहीं करते उस टाइम पे। उसको बोले ठीक है, बोल तो रहा है कम से कम, तो केवल आप बोलना शुरू कीजिए। उच्चारण अभी हम कक्षा में जब पढ़ेंगे वहां उच्चारण नहीं ठीक करना है हमको। व्याकरण की दृष्टि से सारी गलतियां ही ठीक करेंगे हम आगे तक। 4 सत्र है हमारे, प्रवेश, परिचय, शिक्षा, कोविद। अभी हमारा केवल प्रवेश हुआ है, केवल एंट्री है। इसके बाद परिचय होगा, इंट्रोडक्शन अभी अगले सेमेस्टर में होगा आपका 6 महीने बाद। तो थोड़ा सा धैर्य रखिए, अपने आप सब आ जाएगा। आपको पता नहीं चलेगा कब आप विद्वान बन गए। नहीं, स्व अध्याय के समय पे कोई साथ में होता नहीं है तो कैसे पता लगेगा हम सही पढ़ रहे हैं या गलत पढ़ रहे हैं? अब व्यक्तिगत इसमें 3-4 एडमिन हैं, आप वहां पर ऑडियो अपना भेजिए और वहां पर आपको उत्तर प्राप्त हो जाएगा। थोड़ा समय लगेगा पर उत्तर देंगे ही देंगे अवश्य। ठीक है, ऐसा आप कर सकते हैं, ये एक विकल्प है। बाकी कक्षा में आप प्रश्न रखिए कि इसको कैसे उच्चारण करना है, कैसे करना है। 10 मिनट पहले आइए, 10 मिनट बाद आइए, 10 मिनट बाद तक रहिए, तो उसमें जो भी आपका संशय है उसका निवारण जैसे अभी कर रहे हैं वैसे होगा, है ना। धन्यवाद जी। अन्य को भी अस्तिवा और कोई नहीं है किसी का प्रश्न? जी बता लीजिए, बोलिए, बढ़ा ली महोदया। अन्य को भी नास्ती। जी बोलिए, कहिए। म्यूट है, आप अनम्यूट करके बोलिए कृपया। अगर हमें कोई दिक्कत होगी पढ़ते वक्त तो हम ग्रुप में मैसेज करके भेज सकते हैं। नहीं, ग्रुप में तो एडमिन के नंबर पर ही। हाँ, एडमिन के नंबर पर ही आप कर सकते हैं, ठीक है। या जो मैं लिंक डालता हूँ आप मेरे नंबर पे कर सकते हैं। बाकी और भी 3-4 एडमिन है, तेजस्विनी जी हैं वहाँ पर, शशांक महोदय हैं, है ना, और भी हैं, तो आप उनको आप मैसेज कर सकते हैं तो उत्तर दे देंगे। थोड़ा सा विलंब होगा, थोड़ा धैर्य रखने की आवश्यकता है। आपने मैसेज किया तो ये नहीं कि तुरंत आ जाएगा, है ना। थोड़ा सा धैर्य रखें, कोई व्यस्त है, कहीं कुछ है, शाम तक या आपको कर ही देंगे मैसेज, वो उत्तर मिल ही जाएगा, है ना। ठीक है जी, हो सके तो लिंक भेज दीजिएगा। लिंक अभी भेजेंगे बोले ना, हो सके तो वो दे दीजिएगा। नहीं, लिंक तो है, इसी लिंक में हम लोग भेज सकते हैं। हाँ, इसी लिंक से जो ये लिंक भेजते हैं उनको भी भेज सकते हैं। जो उस ग्रुप के एडमिन है उनको आप मैसेज कर सकते हैं बेझिझक। आप किसी भी एडमिन को मैसेज कर सकते हैं कि मुझे ये समस्या है, ये नहीं समझ में आ रहा है। ठीक है जी जी।
धन्यवाद। चला इदानीं शुभरात्रि, सर्वे गच्छन्तु। शुभरात्रि। धन्यवाद। शुभरात्रि, पुनः मिलामः। जी, पुनः मिलामः। शुभरात्रि।